ओम श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टमे पाठे वयं तत्र पठितवन्तः श्वल्कवल्कपरिभाषणे ष्णिः स्नेहने स्फिट इत्येके स्मिट अनादरे श्मिङ् इत्येके श्लिष श्लेषणे पथिगतौ पिच्छकुट्टने छदि संवरणे इति एतान् धातून् वयं गते पाठे पठितवन्तः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। ङित्वस्य अवयवे अचरितार्थत्वादिति। ण्यन्तावयवे श्मिङ् धातौ ङित्वं व्यर्थं तस्य णिचं विना प्रयोगाभावात्। ततश्चावयवे श्रुतं ङित्वं ण्यन्तादेव कार्यं साधयतीत्यर्थः। स्माययते इति णिचि वृद्धौ आयादेशे स्मायि इति ण्यन्ताल्लटस्तिपि शपि गुणायादेशौ इति भावः असिष्मयत इति एतावत्पर्यन्तः च व्याख्यायाः भागः अस्माभिः गते पाठे पठितः। एषः अस्मत्क्रमे अष्टमः पाठः चुरादिप्रकरणस्य प्रवृत्तः। अधुना तावत् चुरादिप्रकरणस्य अस्य नवमः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र अग्रिमः धातुः पठनीयः अस्ति। तत्र कथयति, मूले कथयति षणदाने। तत्र इदमपि उक्तं यत् प्रायेण अयं विपूर्वः नाम वि उपसर्गपूर्वकतया अस्य धातोः प्रयोगः क्रियते। विश्राणयति इति तत्र वि उपसर्गपूर्वकतया एकं रूपं तत्र प्रदत्तं वर्तते। अस्य सर्वाणि रूपाणि वयं वदामः। तत्र लटि परस्मैपदपक्षे विश्राणयति विश्राणयतः विश्राणयन्ति विश्राणयसि विश्राणयथः विश्राणयथ विश्राणयामि विश्राणयावः विश्राणयामः। ततः आत्मनेपदपक्षे विश्राणयते विश्राणयेते विश्राणयन्ते विश्राणयसे विश्राणयेथे विश्राणयध्वे विश्राणये विश्राणयावहे विश्राणयामहे। लिटि परस्मैपदपक्षे श्राणयाञ्चकार श्राणयाञ्चक्रतुः श्राणयाञ्चक्रुः श्राणयाञ्चकर्थ श्राणयाञ्चक्रतुः श्राणयाञ्चक्रा श्राणयाञ्चकार श्राणयाञ्चकर श्राणयाञ्चक्रुव श्राणयाञ्चक्रुम। भुवः अनुप्रयोगे श्राणयां बभूव श्राणयां बभूवतुः श्राणयां बभूवुः श्राणयां बभूविथ श्राणयां बभूवथुः श्राणयां बभूव श्राणयां बभूव श्राणयां बभूविव श्राणयां बभूविम। असः अनुप्रयोगे श्राणयामास श्राणयामासतुः श्राणयामासुः श्राणयामासिथ श्राणयामासथुः श्राणयामास श्राणयामास श्राणयामासिव श्राणयामासिम। लुटि नैव लिटि आत्मनेपदपक्षे श्राणयाञ्चक्रे श्राणयाञ्चक्राते श्राणयाञ्चक्रिरे
श्राणयाञ्च कृषे श्राणयाञ्च क्राथे श्राणयाञ्च कृड्ढे श्राणयाञ्चक्रे श्राणयाञ्च कृबहे श्राणयाञ्च कृमहे। लुटि परस्मैपदपक्षे श्राणयिता श्राणयितारौ श्राणयितारः श्राणयितासि श्राणयितास्थः श्राणयितास्थ श्राणयितास्मि श्राणयितास्वः श्राणयितास्मः। आत्मनेपदपक्षे श्राणयिता श्राणयितारौ श्राणयितारः श्राणयितासे श्राणयितासाथे श्राणयिताध्वे श्राणयिताहे श्राणयितास्वहे श्राणयितास्महे। लृटि परस्मैपदपक्षे श्राणयिष्यति श्राणयिष्यतः श्राणयिष्यन्ति श्राणयिष्यसि श्राणयिष्यथः श्राणयिष्यथ श्राणयिष्यामि श्राणयिष्यावः श्राणयिष्यामः। आत्मनेपदपक्षे श्राणयिष्यते श्राणयिष्येते श्राणयिष्यन्ते श्राणयिष्यसे श्राणयिष्येथे श्राणयिष्यध्वे श्राणयिष्ये श्राणयिष्यावहे श्राणयिष्यामहे। लोटि परस्मैपदपक्षे श्राणयतु श्राणयतात् श्राणयतां श्राणयन्तु श्राणय श्राणयतात् श्राणयतं श्राणयत श्राणयानि श्राणयाव श्राणयाम। आत्मनेपदपक्षे श्राणयतां श्राणयेतां श्राणयन्तां श्राणयस्व श्राणयेथां श्राणयध्वं श्राणयै श्राणयावहै श्राणयामहै। लङि परस्मैपदपक्षे अश्राणयत् अश्राणयताम् अश्राणयन् अश्राणयः अश्राणयतम् अश्राणयत अश्राणयम् अश्राणयाव अश्राणयाम। आत्मनेपदपक्षे अश्राणयत अश्राणयेताम् अश्राणयन्त अश्राणयथाः अश्राणयेथाम् अश्राणयध्वम् अश्राणये अश्राणयावहि अश्राणयामहि। ततः अत्र सर्वत्र भवन्तः वि इति उपसर्गमपि योजयन्तः भवन्तु। प्रायेण इत्युक्तं क्वचित् उपसर्गराहित्यमपि भवितुमर्हति। आम् लङि तदेव वि इति उपसर्गं योजयामः चेत् उपसर्गानन्तरं तत्र धातोः च पूर्वम् अडागमः भविष्यति। तथा चेत् व्यश्राणयत् व्यश्राणयतां व्यश्राणयन् व्यश्राणयः व्यश्राणयतं व्यश्राणयत व्यश्राणयं व्यश्राणयाव व्यश्राणयाम इति परस्मैपदपक्षे व्यश्राणयत व्यश्राणयेतां व्यश्राणयन्त व्यश्राणयथाः व्यश्राणयेथां व्यश्राणयध्वं व्यश्राणये व्यश्राणयावहि व्यश्राणयामहि इति आत्मनेपदपक्षे रूपाणि भवन्ति। विधिलिङ्गे परस्मैपदपक्षे श्राणयेत् श्राणयेतां श्राणयेयुः श्राणयेः श्राणयेतं श्राणयेत श्राणयेयं श्राणयेव श्राणयेम। आत्मनेपदपक्षे श्राणयेत श्राणयेयातां श्राणयेरन् श्राणयेथाः श्राणयेयाथां श्राणयेध्वं श्राणयेय श्राणयेवहि श्राणयेमहि। आशीलिङ्गे परस्मैपदपक्षे श्राण्यात् श्राण्यास्तां श्राण्यासुः श्राण्याः श्राण्यास्तं श्राण्यास्त श्राण्यासं श्राण्यास्व श्राण्यास्म। आत्मनेपदपक्षे श्राणयिषीष्ट श्राणयिषीयास्तां श्राणयिषीरन् श्राणयिषीष्ठाः श्राणयिषीयास्थां श्राणयिषीध्वं श्राणयिषीय श्राणयिषीवहि श्राणयिषीमहि। ततः लुङि परस्मैपदपक्षे अशिश्रणत् अशिश्रणताम् अशिश्रणन् अशिश्रणः अशिश्रणः अशिश्रणतम् अशिश्रणत अशिश्रणम् अशिश्रणाव अशिश्रणाम। आत्मनेपदपक्षे अशिश्रणत अशिश्रणेताम् अशिश्रणन्त अशिश्रणथाः अशिश्रणेथाम् अशिश्रणध्वम् अशिश्रणे अशिश्रणावहि अशिश्रणामहि। लृङि परस्मैपदपक्षे अश्राणयिष्यत् अश्राणयिष्यताम् अश्राणयिष्यन् अश्राणयिष्यः अश्राणयिष्यतम् अश्राणयिष्यत
अश्राणयिष्यम् अश्राणयिष्याव अश्राणयिष्याम। आत्मनेपदपक्षे अश्राणयिष्यत अश्राणयिष्येताम् अश्राणयिष्यन्त अश्राणयिष्यथाः अश्राणयिष्येथाम् अश्राणयिष्यध्वम् अश्राणयिष्ये अश्राणयिष्यावहि अश्राणयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रे धातुः अस्ति तड आघाते, तस्य एकं क्रियापदं प्रदत्तं वर्तते ताडयति। अतः तडधातोः रूपाणि वदामः। लटिपरस्मैपदे ताडयति ताडयतः ताडयन्ति ताडयसि ताडयथः ताडयथ ताडयामि ताडयावः ताडयामः। आत्मनेपदपक्षे ताडयते ताडयेते ताडयन्ते ताडयसे ताडयेथे ताडयध्वे ताडये ताडयावहे ताडयामहे। लिटि परस्मैपदपक्षे ताडयाञ्चकार ताडयाञ्चक्रतुः ताडयाञ्चक्रुः ताडयाञ्चकर्थ ताडयाञ्चकृथुः ताडयाञ्चक्र ताडयाञ्चकार ताडयाञ्चकर ताडयाञ्चक्रुव ताडयाञ्चक्रुम। भुवः अनुप्रयोगे ताडयाम्बभुव ताडयाम्बभूवत्तुः ताडयाम्बभूवुः ताडयाम्बभूविथ ताडयाम्बभूवथुः ताडयाम्बभूव ताडयाम्बभूव ताडयाम्बभूविव ताडयाम्बभूविम। असः अनुप्रयोगे ताडयामास ताडयामासतुः ताडयामासुः ताडयामासिथ ताडयामासथुः ताडयामास ताडयामास ताडयामासिव ताडयामासिम। आत्मनेपदपक्षे ताडयाञ्चक्रे ताडयाञ्चक्राते ताडयाञ्चक्रिरे ताडयाञ्चकृषे ताडयाञ्चक्राथे ताडयाञ्चक्रिड्ढे ताडयाञ्चक्रे ताडयाञ्चक्रुवहे ताडयाञ्चक्रिमहे। लुटि परस्मैपदपक्षे ताडयिता ताडयितारौ ताडयितारः ताडयितासे ताडयितासाथे ताडयिताहे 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 ताडयितास्वहे ताडयितास्महे इति आत्मनेपदपक्षे रूपाणि। लृटि परस्मैपदपक्षे ताडयिष्यति ताडयिष्यतः ताडयिष्यन्ति ताडयिष्यसि ताडयिष्यतः ताडयिष्यथ ताडयिष्यामि ताडयिष्यावः ताडयिष्यामः। आत्मनेपदपक्षे ताडयिष्यते ताडयिष्येते ताडयिष्यन्ते ताडयिष्यसे ताडयिष्येथे ताडयिष्यध्वे ताडयिष्ये ताडयिष्यावहे ताडयिष्यामहे। लोटि परस्मैपदपक्षे ताडयतु ताडयतात ताडयतां ताडयन्तु ताडय ताडयतात ताडयतं ताडयत ताडयानि ताडयाव ताडयाम। आत्मनेपदपक्षे ताडयतां ताडयेतां ताडयन्तां ताडयस्व ताडयेथां ताडयध्वं ताडयै ताडयावहै ताडयामहै। लङि परस्मैपदपक्षे अताडयत् अताडयताम् अताडयन् अताडयः अताडयतम् अताडयत अताडयम् अताडयाव अताडयाम। ततः लङि आत्मनेपदपक्षे अताडयत अताडयेताम् अताडयन्त अताडयथाः अताडयेथाम् अताडयध्वम् अताडये अताडयावहि अताडयामहि। विधिलिङि परस्मैपदपक्षे ताडयेत् ताडयेतां ताडयेयुः ताडयेः ताडयेतं ताडयेत ताडयेयं ताडयेव ताडयेम। आत्मनेपदपक्षे ताडयेत ताडयेयातां ताडयेरन् ताडयेथाः ताडयेयाथां ताडयेध्वं ताडयेय ताडयेवहि ताडयेमहि। आशीर्लिङि परस्मैपदपक्षे ताड्यात् ताड्यास्तां ताड्यासुः ताड्याः ताड्यास्तं ताड्यास्त ताड्यासं ताड्यास्व ताड्यास्म। आत्मनेपदपक्षे ताडयिषीष्ट ताडयिषीयास्तां ताडयिषीरन् ताडयिषीष्ठाः ताडयिषीयास्थां ताडयिषीढ्वं ताडयिषीय ताडयिषीवहि ताडयिषीमहि। लुङि परस्मैपदपक्षे अतितडत् अतितडताम् अतितडन् अतितडः अतितडतम् अतितडत
अतितडम् अतितडाव अतितडाम। ततः लृङि अताडयिष्यत् अताडिष्यताम् अताडयिष्यन् अताडयिष्यः अताडयिष्यतम् अताडयिष्यत अताडयिष्यम् अताडयिष्याव अताडयिष्याम। लृङि अताडयिष्यत अताडयिष्येताम् अताडयिष्यन्त अताडयिष्यथाः अताडयिष्येथाम् अताडयिष्यध्वम् अताडयिष्ये अताडयिष्यावहि अताडयिष्यामहि इति इमानि भवन्ति रूपाणि। तड ताड तड आघाते इति धातोः अग्रिमः धातुः वर्तते खड इति। खडखडी कडिभेदने एते त्रयः धातवः पठ्यमानाः वर्तन्ते। एतेषां क्रमशः खाडयति खण्डयति कण्डयति इति इमानि रूपाणि प्रदत्तानि वर्तन्ते। क्रमशः वदामः। आदौ खड धातोः रूपाणि वदामः। खड इत्येतस्य तत्र लटि परस्मैपदपक्षे खाडयति खाडयतः खाडयन्ति खाडयसि खाडयथः खाडयथ खाडयामि खाडयावः खाडयामः। आत्मनेपदपक्षे खाडयते खाडयेते खाडयन्ते खाडयसे खाडयेथे खाडयध्वे खाडये खाडयावहे खाडयामहे। ततः लिटि परस्मैपदपक्षे खाडयाञ्चकार खाडयाञ्चक्रतुः खाडयाञ्चक्रुः खाडयाञ्चकर्थ खाडयाञ्चक्रतुः खाडयाञ्चक्र खाडयाञ्चकर खाडयाञ्चकार खाडयाञ्चकर खाडयाञ्चकृव खाडयाञ्चकृम। भुवः अनुप्रयोगे खाडयां बभूव खाडयां बभूवतुः खाडयां बभूवुः खाडयां बभूविथ खाडयां बभूवथुः खाडयां बभूव खाडयां बभूव खाडयां बभूविव खाडयां बभूविम। असः अनुप्रयोगे खाडयामास खाडयामासतुः खाडयामासुः खाडयामासिथ खाडयामासथुः खाडयामास खाडयामास खाडयामासिव खाडयामासिम। ततः लुटि परस्मैपदपक्षे खाडयिता खाडयितारौ खाडयितारः खाडयितासि खाडयितास्थः खाडयितास्थ खाडयितास्मि खाडयितास्वः खाडयितास्मः। आत्मनेपदपक्षे खाडयिता खाडयितारौ खाडयितारः खाडयितासे खाडयितासाथे खाडयिताध्वे खाडयिताहे खाडयितास्वहे खाडयितास्महे। ततः लृटि परस्मैपदपक्षे खाडयिष्यति खाडयिष्यतः खाडयिष्यन्ति खाडयिष्यसि खाडयिष्यथः खाडयिष्यथ खाडयिष्यामि खाडयिष्यावः खाडयिष्यामः। आत्मनेपदपक्षे खाडयिष्यते खाडयिष्येते खाडयिष्यन्ते खाडयिष्यसे खाडयिष्येथे खाडयिष्यध्वे खाडयिष्ये खाडयिष्यावहे खाडयिष्यामहे। ततः लोटि परस्मैपदपक्षे खाडयतु खाडयतात् खाडयतां खाडयन्तु खाडय खाडयतात् खाडयतं खाडयत खाडयं खाडयानि खाडयाव खाडयाम। आत्मनेपदपक्षे खाडयतां खाडयेतां खाडयन्तां खाडयस्व खाडयेथां खाडयध्वं खाडयै खाडयावहै खाडयामहै। लङि परस्मैपदपक्षे अखाडयत् अखाडयताम् अखाडयन् अखाडयः अखाडयतम् अखाडयत अखाडयम् अखाडयाव अखाडयाम। आत्मनेपदपक्षे अखाडयत अखाडयेताम् अखाडयन्त अखाडयथाः अखाडयेथाम् अखाडयध्वम् अखाडये अखाडयावहि अखाडयामहि। विधिलिङि परस्मैपदपक्षे खाडयेत् खाडयेयातां खाडयेयुः खाडयेः खाडयेये खाडयेः खाडयेयाथां नैव खाडयेत् खाडयेतां खाडयेयुः खाडयेः खाडयेतं खाडयेत खाडयेयं खाडयेव खाडयेम। आत्मनेपदपक्षे खाडयेत खाडयेयातां खाडयेरन् खाडयेथाः खाडयेयाथां खाडयेध्वं खाडयेय खाडयेवहि खाडयेमहि। आशीर्लिङि परस्मैपदपक्षे खाड्यात् खाड्यास्तां खाड्यासुः खाड्याः खाड्यास्तं खाड्यास्त खाड्यासं खाड्यास्व खाड्यास्म। आत्मनेपदपक्षे खाडयिषीष्ट खाडयिषीयास्तां खाडयिषीरन् खाडयिषीष्ठाः खाडयिषीयास्थां खाडयिषीध्वं खाडयिषीय खाडयिषीवहि खाडयिष्यीमहि। ततः
लङि नैव लुङि परस्मैपदपक्षे अचीखडत् अचीखडताम् अचीखडन् अचीखडः अचीखडतम् अचीखडत अचीखडम् अचीखडाव अचीखडाम आत्मनेपदपक्षे अचीखडत अचीखडेताम् अचीखडन्त अचीखडथाः अचीखडेथाम् अचीखडध्वम् अचीखडे अचीखडावहि अचीखडामहि। ततः लृङि परस्मैपदपक्षे अखाडयिष्यत् अखाडयिष्यताम् अखाडयिष्यन् अखाडयिष्यः अखाडयिष्यतम् अखाडयिष्यत अखाडयिष्यम् अखाडयिष्याव अखाडयिष्याम। आत्मनेपदपक्षे अखाडयिष्यत अखाडयिष्येताम् अखाडयिष्यन्त अखाडयिष्यथाः अखाडयिष्येथाम् अखाडयिष्यध्वम् अखाडयिष्ये अखाडयिष्यावहे वहि अखाडयिष्यामहि इति इमानि रूपाणि भवन्ति। ततः अग्रे तत्र अग्रिमः धातुः भवति खडि इति इदित् भवति एषः धातुः। अतः अत्र णिजभावपक्षे अपि रूपाणि भविष्यन्ति। आदौ णिच् पक्षे रूपाणि वदामः। तत्र इदित्वात् नुम् अत्र स्मर्तव्यः। लटि परस्मैपदे खण्डयति खण्डयतः खण्डयन्ति खण्डयसि खण्डयर्थः खण्डयथ खण्डयामि खण्डयावः खण्डयामः। आत्मनेपदपक्षे खण्डयते खण्डयेते खण्डयन्ते खण्डयसे खण्डयेथे खण्डयद्धे खण्डये खण्डयावहे खण्डयामहे। लिटि परस्मैपदपक्षे खण्डयाञ्चकार खण्डयाञ्चक्रतुः खण्डयाञ्चक्रुः खण्डयाञ्चकर्थ खण्डयाञ्चकृतुः खण्डयाञ्चक्र खण्डयाञ्चकार खण्डयाञ्चकर खण्डयाञ्चकृव खण्डयाञ्चकृम। भुवः अनुप्रयोगे खण्डयां बभूव खण्डयां बभूवतुः खण्डयां बभूवुः खण्डयां बभूविथ खण्डयां बभूवथुः खण्डयां बभूव खण्डयां बभूव खण्डयां बभूविव खण्डयां बभूविम। असः अनुप्रयोगे खण्डयामास खण्डयामासतुः खण्डयामासुः खण्डयामासिथ खण्डयामासथुः खण्डयामास खण्डयामास खण्डयामासिव खण्डयामासिम। ततः अग्रे लुटि परस्मैपदपक्षे तत्र खण्डयिता खण्डयितारौ खण्डयितारः खण्डयितासि खण्डयितास्थः खण्डयितास्थ खण्डयितास्मि खण्डयितास्वः खण्डयितास्मः। आत्मनेपदपक्षे खण्डयिता खण्डयितारौ खण्डयितारः खण्डयितासे खण्डयितासाथे खण्डयिताद्धे खण्डयिताहे खण्डयितास्वहे खण्डयितास्महे। ततः लृटः परस्मैपदपक्षे खण्डयिष्यति खण्डयिष्यतः खण्डयिष्यन्ति खण्डयिष्यसि खण्डयिष्यथः खण्डयिष्यथ खण्डयिष्यामि खण्डयिष्यावः खण्डयिष्यामः। आत्मनेपदपक्षे खण्डयिष्यते खण्डयिष्येते खण्डयिष्यन्ते खण्डयिष्यसे खण्डयिष्येथे खण्डयिष्यद्धे खण्डयिष्ये खण्डयिष्यावहे खण्डयिष्यामहे। ततः लोटि परस्मैपदपक्षे खण्डयतु खण्डयतात् खण्डयतां खण्डयन्तु खण्डय खण्डयतात् खण्डयतं खण्डयत खण्डयानि खण्डयाव खण्डयाम। आत्मनेपदपक्षे खण्डयतां खण्डयेतां खण्डयन्तां खण्डयस्व खण्डयेथां खण्डयध्वं खण्डयै खण्डयावहै खण्डयामहै। लङि परस्मैपदपक्षे अखण्डयत् अखण्डयताम् अखण्डयन् अखण्डयः अखण्डयतम् अखण्डयत अखण्डयम् अखण्डयाव अखण्डयाम। आत्मनेपदपक्षे अखण्डयत अखण्डयेताम् अखण्डयन्त अखण्डयथाः अखण्डयेथाम् अखण्डयध्वम् अखण्डये अखण्डयावहि अखण्डयामहि। ततः विधिलिङि परस्मैपदपक्षे खण्डयेत् खण्डयेतां खण्डयेयुः खण्डयेः खण्डयेतं खण्डयेत खण्डयेयं खण्डयेव खण्डयेम। आत्मनेपदपक्षे खण्डयेत खण्डयेयातां खण्डयेरन् खण्डयेथाः खण्डयेयाथां खण्डयेध्वं खण्डयेय खण्डयेवहि खण्डयेमहि। ततः आशीलिङि परस्मैपदपक्षे खण्ड्यात् खण्ड्यास्तां खण्ड्यासुः खण्ड्याः खण्ड्यास्तं खण्ड्यास्त खण्ड्यासं खण्ड्यास्व खण्ड्यास्म। आत्मनेपदपक्षे खण्डयिशीष्ट खण्डयिषीयास्तां खण्डयिषीरन् खण्डयिशीष्ठाः खण्डयिषीयास्थां खण्डयिषीध्वं खण्डयिषीय खण्डयिषीवहि खण्डयिषीमहि।
लुङि परस्मैपदपक्षे अचखण्डत् अचखण्डताम् अचखण्डन् अचखण्डः अचखण्डतम् अचखण्डत अचखण्डम् अचखण्डाव अचखण्डाम। आत्मनेपदपक्षे अचखण्डत अचखण्डेताम् अचखण्डन्त अचखण्डथाः अचखण्डेताम् अचखण्डेथाम् अचखण्डध्वम् अचखण्डे अचखण्डावहि अचखण्डामहि। लृङि परस्मैपदपक्षे अखण्डयिष्यत् अखण्डयिष्यताम् अखण्डयिष्यन् अखण्डयिष्यः अखण्डयिष्यतम् अखण्डयिष्यत अखण्डयिष्यम् अखण्डयिष्याव अखण्डयिष्याम। आत्मनेपदपक्षे अखण्डयिष्यत अखण्डयिष्येताम् अखण्डयिष्यन्त अखण्डयिष्यथाः अखण्डयिष्येथाम् अखण्डयिष्यध्वम् अखण्डयिष्ये अखण्डयिष्यावहि अखण्डयिष्यामहि। इदित्करणं णिचः पाक्षिकत्वे लिङ्गम् इत्युक्तम्। अतः निजभावपक्षे लटि खण्डति खण्डतः खण्डन्ति खण्डसि खण्डथः खण्डथ खण्डामि खण्डावः खण्डामः। लिटि चखण्ड चखण्डतुः चखण्डुः चखण्डिथ चखण्डथुः चखण्ड चखण्ड चखण्डिव चखण्डिम। लुटि खण्डिता खण्डितारो खण्डितारः खण्डितासि खण्डितास्थः खण्डितास्था खण्डितास्मि खण्डितास्वः खण्डितास्मः। लृटि खण्डिष्यति खण्डिष्यतः खण्डिष्यन्ति खण्डिष्यसि खण्डिष्यथः खण्डिष्यथ खण्डिष्यामि खण्डिष्यावः खण्डिष्यामः। लोटि खण्डतु खण्डतात् खण्डतां खण्डन्तु खण्डखण्डतात् खण्डतं खण्डत खण्डानि खण्डाव खण्डाम। लङि अखण्डत् अखण्डताम् अखण्डन् अखण्डः अखण्डतम् अखण्डत अखण्डम् अखण्डाव अखण्डाम। विधिलिङि खण्डेत् खण्डेतां खण्डेयुः खण्डेः खण्डेतं खण्डेत खण्डेयं खण्डेव खण्डेम। आशीलिङि खण्ड्यात् खण्ड्यास्तां खण्ड्यासुः खण्ड्याः खण्ड्यास्तं खण्ड्यास्ता खण्ड्यासं खण्ड्यास्व खण्ड्यास्म। लुङि अखण्डीत् अखण्डिष्टाम् अखण्डिषुः अखण्डीः अखण्डिष्टम् अखण्डिष्ट अखण्डिषम् अखण्डिष्व अखण्डिष्म। लृङि अखण्डिष्यत् अखण्डिष्यताम् अखण्डिष्यन् अखण्डिष्यः अखण्डिष्यतम् अखण्डिष्यत अखण्डिष्यम् अखण्डिष्याव अखण्डिष्यामः। ततः अग्रे भवति धातुः कडि अयमपि इदित्। अतः अत्रापि नुमागमः णिज्विकल्पश्च। णिजः पक्षयादौ वदामः परस्मैपदे लटि कण्डयति कण्डयतः कण्डयन्ति कण्डयसि कण्डयथः कण्डयथ कण्डयामि कण्डयावः कण्डयामः। आत्मनेपदपक्षे कण्डयते कण्डयेते कण्डयन्ते कण्डयसे कण्डयेथे कण्डयध्वे कण्डये कण्डयावहे कण्डयामहे। लिटि कण्डयाञ्चकार कण्डयाञ्चक्रतुः कण्डयाञ्चक्रुः कण्डयाञ्चकर्थ कण्डयाञ्चकृथुः कण्डयाञ्चक्रकण्डयाञ्चकार कण्डयाञ्चकरकण्डयाञ्चकृव कण्डयाञ्चकृम। भुवः अनुप्रयोगे कण्डयाम्बभुव कण्डयाम्बभुवतुः कण्डयाम्बभूवुः कण्डयाम्बभूविथ कण्डयाम्बभूवथुः कण्डयाम्बभूव कण्डयाम्बभूव कण्डयाम्बभूविव कण्डयाम्बभूविम। ततः असः अनुप्रयोगे कण्डयामास कण्डयामासतुः कण्डयामासुः कण्डयामासिथ कण्डयामासथुः कण्डयामास कण्डयामास कण्डयामासिव कण्डयामासिम। आत्मनेपदपक्षे कण्डयाञ्चक्रे कण्डयाञ्चक्राते कण्डयाञ्चक्रिरे कण्डयाञ्चकृषे कण्डयाञ्चक्राथे कण्डयाञ्चकृष्वे कण्डयाञ्चक्रे कण्डयाञ्चकृवहे कण्डयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे कण्डयिता कण्डयितारौ कण्डयितारः कण्डयितासि कण्डयितास्थः कण्डयितास्था कण्डयितास्मि कण्डयितास्वः कण्डयितास्मः। आत्मनेपदपक्षे कण्डयिता कण्डयितारौ कण्डयितारः कण्डयितासे कण्डयितासाथे कण्डयिताध्वे कण्डयिताहे कण्डयितास्वहे कण्डयितास्महे। लृटि परस्मैपदपक्षे कण्डयिष्यति कण्डयिष्यतः कण्डयिष्यन्ति कण्डयिष्यसि कण्डयिष्यथः कण्डयिष्यथ कण्डयिष्यामि कण्डयिष्यावः कण्डयिष्यामः। आत्मनेपदपक्षे कण्डयिष्यते कण्डयिष्येते कण्डयिष्यन्ते कण्डयिष्यसे कण्डयिष्येथे कण्डयिष्यध्वे कण्डयिष्ये कण्डयिष्यावहे कण्डयिष्यामहे। लोटि परस्मैपदपक्षे
खण्डयतु खण्डयतात् खण्डयतां खण्डयन्तु खण्डय खण्डयतात् खण्डयतं खण्डयत खण्डयानि खण्डयाव खण्डयाम। आत्मनेपदपक्षे खण्डयतां खण्डयेतां खण्डयन्तां खण्डयस्व खण्डयेतां खण्डयध्वं खण्डयै खण्डयावहै खण्डयामहै। लङि परस्मैपदपक्षे अखण्डयत् अखण्डयताम् अखण्डयन् अखण्डयः अखण्डयतम् अखण्डयत अखण्डयम् अखण्डयाव अखण्डयाम। आत्मनेपदपक्षे अखण्डयत अखण्डयेताम् अखण्डयन्त अखण्डयथाः अखण्डयेथाम् अखण्डयध्वम् अखण्डये अखण्डयावहि अखण्डयामहि। विधिलिङ्गि परस्मैपदपक्षे खण्डयेत् खण्डयेतां खण्डयेयुः खण्डयेः खण्डयेतं खण्डयेत खण्डयेयं खण्डयेव खण्डयेम। आत्मनेपदपक्षे खण्डयेत खण्डयेयातां खण्डयेरन् खण्डयेथाः खण्डयेयाथां खण्डयेध्वं खण्डयेय खण्डयेवहि खण्डयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे खण्ड्यात् खण्ड्यास्तां खण्ड्यासुः खण्ड्याः खण्ड्यास्तं खण्ड्यास्त खण्ड्यासं खण्ड्यास्व खण्ड्यास्म। आत्मनेपदपक्षे खण्डयिषीष्ट खण्डयिषीयास्तां खण्डयिषीरन् खण्डयिषीष्ठाः खण्डयिषीयास्थां खण्डयिषीढ्वं खण्डयिषीय खण्डयिषीवहि खण्डयिषीमहि। लुङि परस्मैपदपक्षे अचकण्डत् अचकण्डताम् अचकण्डन् अचकण्डः अचकण्डतम् अचकण्डत अचकण्डम् अचकण्डाव अचकण्डाम। आत्मनेपदपक्षे अचकण्डत अचकण्डेताम् अचकण्डन्त अचकण्डथाः अचकण्डेथाम् अचकण्डध्वम् अचकण्डे अचकण्डावहि अचकण्डामहि। आशीर्लिङ्गि परस्मैपदपक्षे अचकण्डयिष्यत् अचकण्डयिष्यताम् अचकण्डिष्यन् अचकण्डयिष्यन् नैव अखण्डयिष्यत् अखण्डयिष्यताम् अखण्डयिष्यन् अखण्डयिष्यः अखण्डयिष्यतम् अखण्डयिष्यत अखण्डयिष्यम् अखण्डयिष्याव अखण्डयिष्याम। आत्मनेपदपक्षे अखण्डयिष्यत अखण्डयिष्येताम् अखण्डयिष्यन्त अखण्डयिष्यथाः अखण्डयिष्येथाम् अखण्डयिष्यध्वम् अखण्डयिष्ये अखण्डयिष्यावहि अखण्डयिष्यामहि। णिचः अभावपक्षे लटि खण्डति खण्डतः खण्डन्ति खण्डसि खण्डथः खण्डथ खण्डामि खण्डावः खण्डामः। लिटि चकण्ड चकण्ड चकण्डतुः चकण्डुः चकण्डिथ चकण्डद्धुः चकण्ड चकण्ड चकण्डिव चकण्डिम। लुटि खण्डिता खण्डितारो खण्डितारः खण्डितासि खण्डितास्थः खण्डितास्थ खण्डितास्मि खण्डितास्वः खण्डितास्मः। लृटि खण्डिष्यति खण्डिष्यतः खण्डिष्यन्ति खण्डिष्यसि खण्डिष्यत्थः खण्डिष्यथ खण्डिष्यामि खण्डिष्यावः खण्डिष्यामः। लोटि खण्डतु खण्डतात् खण्डतां खण्डन्तु खण्डतात् खण्डतं खण्डत खण्डानि खण्डाव खण्डाम। लङि अखण्डत् अखण्डताम् अखण्डन् अखण्डः अखण्डतम् अखण्डत अखण्डम् अखण्डाव अखण्डाम। विधिलिङ्गि खण्डेत् खण्डेतां खण्डेयुः खण्डेः खण्डेतं खण्डेत खण्डेयं खण्डेव खण्डेम। आशीर्लिङ्गि खण्ड्यात् खण्ड्यास्तां खण्ड्यासुः खण्ड्याः खण्ड्यास्तं खण्ड्यास्त खण्ड्यासं खण्ड्यास्व खण्ड्यास्म। लुङि अखण्डीत् अखण्डिष्टाम् अखण्डिषुः अखण्डीः अखण्डिष्टम् अखण्डिष्ट अखण्डिषम् अखण्डिष्व अखण्डिष्म। लृङि अखण्डिष्यत् अखण्डिष्यताम् अखण्डिष्यन् अखण्डिष्यः अखण्डिष्यतम् अखण्डिष्यत अखण्डिष्यम् अखण्डिष्याव अखण्डिष्याम इति इमानि रूपाणि अत्र भवन्ति। अग्रे धातुः भवति गुडिवेष्टने वेष्टनार्थकः धातुः अस्ति नैव। ततः पूर्वं कुडि इत्यस्ति खलु कुडिरक्षणे कडी इत्येतस्य रूपाणि उक्तानि कुडिरक्षणे इति अस्ति। अस्तु अस्य रूपाणि आदौ कथयामः। अयमपि इदित् अतः पूर्ववत् णिज् विकल्पः। णिचि परस्मैपदे लटि कुण्डयति कुण्डयतः कुण्डयन्ति कुण्डयसि कुण्डयथः कुण्डयथ कुण्डयामि कुण्डयावः कुण्डयामः। ततः आत्मनेपदपक्षे कुण्डयते कुण्डयेते कुण्डयन्ते कुण्डयसे कुण्डयेथे कुण्डयध्वे कुण्डये कुण्डयावहे कुण्डयामहे। लिटि परस्मैपदपक्षे कुण्डयाञ्चकार कुण्डयाञ्चक्रतुः कुण्डयाञ्चक्रुः कुण्डयाञ्चकर्थ कुण्डयाञ्चक्रतुः कुण्डयाञ्चक्र कुण्डयाञ्चकार कुण्डयाञ्चकर कुण्डयाञ्चकृव कुण्डयाञ्चकृम। आत्मनेपदपक्षे नैव भुवः अनुप्रयोगे कुण्डयाम्बभुव कुण्डयाम्बभुवतुः कुण्डयाम्बभुवुः कुण्डयाम्बभुविथ कुण्डयाम्बभुवथुः कुण्डयाम्बभुव
कुण्डयां बभूव कुण्डयां बभूविव कुण्डयां बभूविम असः अनुप्रयोगे कुण्डयामास कुण्डयामासतुः कुण्डयामासुः कुण्डयामासिथ कुण्डयामासथुः कुण्डयामास कुण्डयामास कुण्डयामासिव कुण्डयामासिम लुटि परस्मैपदपक्षे कुण्डयिता कुण्डयितारो कुण्डयितारः कुण्डयितासि कुण्डयितास्थः कुण्डयितास्थ कुण्डयितास्मि कुण्डयितास्वः कुण्डयितास्मः आत्मनेपदपक्षे कुण्डयिता कुण्डयितारो कुण्डयितारः कुण्डयितासे कुण्डयितासाथे कुण्डयिताध्वे कुण्डयिताहे कुण्डयितास्वहे कुण्डयितास्महे लृटि परस्मैपदपक्षे कुण्डयिष्यति कुण्डयिष्यतः कुण्डयिष्यन्ति कुण्डयिष्यसि कुण्डयिष्यथः कुण्डयिष्यथ कुण्डयिष्यन् कुण्डयिष्यामि कुण्डयिष्यावः कुण्डयिष्यामः आत्मनेपदपक्षे कुण्डयिष्यते कुण्डयिष्येते कुण्डयिष्यन्ते कुण्डयिष्यसे कुण्डयिष्येथे कुण्डयिष्यध्वे कुण्डयिष्ये कुण्डयिष्यावहे कुण्डयिष्यामहे लोटि परस्मैपदपक्षे कुण्डयतु कुण्डयतात् कुण्डयतां कुण्डयन्तु कुण्डय कुण्डयतात् कुण्डयतं कुण्डयत कुण्डयानि कुण्डयाव कुण्डयाम आत्मनेपदपक्षे कुण्डयतां कुण्डयेतां कुण्डयन्तां कुण्डयस्व कुण्डयेतां कुण्डयध्वं कुण्डयै कुण्डयावहै कुण्डयामहि लङि परस्मैपदपक्षे अकुण्डयत् अकुण्डयताम् अकुण्डयन् अकुण्डयः अकुण्डयतम् अकुण्डयत अकुण्डयम् अकुण्डयाव अकुण्डयाम आत्मनेपदपक्षे अकुण्डयत अकुण्डयेताम् अकुण्डयन्त अकुण्डयथाः अकुण्डयेथाम् अकुण्डयध्वम् अकुण्डये अकुण्डयावहि अकुण्डयामहि विधिलिङि परस्मैपदपक्षे कुण्डयेत् कुण्डयेतां कुण्डयेयुः कुण्डयेः कुण्डयेतं कुण्डयेत कुण्डयेयं कुण्डयेव कुण्डयेम आत्मनेपदपक्षे कुण्डयेत कुण्डयेयातां कुण्डयेरन् कुण्डयेथाः कुण्डयेयाथां कुण्डयेध्वं कुण्डयेय कुण्डयेवहि कुण्डयेमहि आशीलिङि परस्मैपदपक्षे कुण्ड्यात् कुण्ड्यास्तां कुण्ड्यासुः कुण्ड्याः कुण्ड्यास्तं कुण्ड्यास्त कुण्ड्यासं कुण्ड्यास्व कुण्ड्यास्म कुण्ड्यास्म आत्मनेपदपक्षे कुण्डयिशीष्ट कुण्डयिषियास्तां कुण्डयिषीरन् कुण्डयिशीष्ठाः कुण्डयिषियास्थां कुण्डयिषीढ्वं कुण्डयिषीय कुण्डयिषीवहि कुण्डयिषीमहि ततः लुङि परस्मैपदपक्षे अचुकुण्डत् अचुकुण्डताम् अचुकुण्डन् अचुकुण्डः अचुकुण्डतम् अचुकुण्डत अचुकुण्डम् अचुकुण्डाव अचुकुण्डाम आत्मनेपदपक्षे अचुकुण्डत अचुकुण्डेताम् अचुकुण्डन्त अचुकुण्डथाः अचुकुण्डेथाम् अचुकुण्डध्वम् अचुकुण्डे अचुकुण्डावहि अचुकुण्डामहि लृङि परस्मैपदपक्षे अकुण्डयिष्यत् अकुण्डयिष्यताम् अकुण्डयिष्यन् अकुण्डयिष्यः अकुण्डयिष्यतम् अकुण्डयिष्यत अकुण्डयिष्यम् अकुण्डयिष्याव अकुण्डयिष्याम आत्मनेपदपक्षे अकुण्डयिष्यत अकुण्डयिष्येताम् अकुण्डयिष्यन्त अकुण्डयिष्यथाः अकुण्डयिष्येथाम् अकुण्डयिष्यध्वम् अकुण्डयिष्ये अकुण्डयिष्यावहि अकुण्डयिष्यामहि ततः लटि परस्मैपदपक्षे कुण्डति कुण्डतः कुण्डन्ति कुण्डसि कुण्डथः कुण्डथ कुण्डामि कुण्डावः कुण्डामः ततः आम् आत्मनेपदपक्षे अनैव लिटि चुकुण्ड चुकुण्डतुः चुकुण्डुः चुकुण्डिथ चुकुण्डथुः चुकुण्ड चुकुण्ड चुकुण्डिव चुकुण्डिम लुटि कुण्डिता कुण्डितारो कुण्डितारः कुण्डितासि कुण्डितास्थः कुण्डितास्थ कुण्डितास्मि कुण्डितास्वः कुण्डितास्मः लृटि कुण्डिष्यति कुण्डिष्यतः कुण्डिष्यन्ति कुण्डिष्यसि कुण्डिष्यथः कुण्डिष्यथः कुण्डिष्यामि कुण्डिष्यावः कुण्डिष्यामः लोटि कुण्डतु कुण्डतात् कुण्डतां कुण्डन्तु कुण्डकुण्डतात् कुण्डतं कुण्डत कुण्डानि कुण्डाव कुण्डाम लङि अकुण्डत् अकुण्डताम् अकुण्डन् अकुण्डः अकुण्डतम् अकुण्डत अकुण्डम् अकुण्डाव अकुण्डाम विधिलिङि कुण्डेत् कुण्डेतां कुण्डेयुः कुण्डेः कुण्डेतं कुण्डेत कुण्डेयं कुण्डेव कुण्डेम आशीलिङि कुण्ड्यात् कुण्ड्यास्तां कुण्ड्यासुः कुण्ड्याः कुण्ड्यास्तं कुण्ड्यास्त कुण्ड्यासं कुण्ड्यास्व कुण्ड्यास्म लुङि अकुण्डीत् अकुण्डिष्टाम् अकुण्डिषुः अकुण्डीः अकुण्डिष्टम् अकुण्डिष्ट अकुण्डिषम् अकुण्डिष्व अकुण्डिष्म लृङि अकुण्डिष्यत् अकुण्डिष्यताम् अकुण्डिष्यन् अकुण्डिष्यः अकुण्डिष्यतम् अकुण्डिष्यत अकुण्डिष्यम् अकुण्डिष्याव अकुण्डिष्याम इति इमानि रूपाणि अत्र भवन्ति ततः अग्रे भवति गुडि वेष्टनार्थकः रक्षणे अपि भवति इति केचन अत्र कुठि इत्यपि केचन पठन्ति अस्तु आदौ गुडि इत्येतस्य एव रूपाणि वदामः आम् लटि परस्मैपदपक्षे
गुण्डयति गुण्डयतः गुण्डयन्ति गुण्डयसि गुण्डयथः गुण्डयथ गुण्डयामि गुण्डयावः गुण्डयामः। आत्मनेपदपक्षे गुण्डयते गुण्डयेते गुण्डयन्ते गुण्डयसे गुण्डयेथे गुण्डयध्वे गुण्डये गुण्डयावहे गुण्डयामहे। लिटि तत्र परस्मैपदपक्षे गुण्डयाञ्चकार गुण्डयाञ्चक्रतुः गुण्डयाञ्चक्रुः गुण्डयाञ्चकर्थ गुण्डयाञ्चकृतुः गुण्डयाञ्चक्र गुण्डयाञ्चकार गुण्डयाञ्चक्र गुण्डयाञ्चकृव गुण्डयाञ्चकृम। भुवः अनुप्रयोगे गुण्डयां बभूव गुण्डयां बभूवतुः गुण्डयां बभूवुः गुण्डयां बभूविथ गुण्डयां बभूवथुः गुण्डयां बभूव गुण्डयां बभूव गुण्डयां बभूविव गुण्डयां बभूविम। असः अनुप्रयोगे गुण्डयामास गुण्डयामासतुः गुण्डयामासुः गुण्डयामासिथ गुण्डयामासतुः गुण्डयामास गुण्डयामास गुण्डयामासिव गुण्डयामासिम। क्रियः अनुप्रयोगे गुण्डयाञ्चक्रे क्षन्तव्यः। क्रियः अनुप्रयोगे आत्मनेपदपक्षे गुण्डयाञ्चक्रे गुण्डयाञ्चक्राते गुण्डयाञ्चक्रिरे गुण्डयाञ्चक्रिषे गुण्डयाञ्चक्राथे गुण्डयाञ्चक्रिड्ढे गुण्डयाञ्चक्रे गुण्डयाञ्चक्रुवहे गुण्डयाञ्चक्रुमहे। लुटि परस्मैपदपक्षे गुण्डयिता गुण्डयितारो गुण्डयितारः गुण्डयितासि गुण्डयितास्थः गुण्डयितास्थ गुण्डयितास्मि गुण्डयितास्वः गुण्डयितास्मः। आत्मनेपदपक्षे गुण्डयिता गुण्डयितारो गुण्डयितारः गुण्डयितासे गुण्डयितासाथे गुण्डयिताध्वे गुण्डयिताहे गुण्डयितास्वहे गुण्डयितास्महे। लृटि परस्मैपदपक्षे गुण्डयिष्यति गुण्डयिष्यतः गुण्डयिष्यन्ति गुण्डयिष्यसि गुण्डयिष्यथः गुण्डयिष्यथ गुण्डयिष्यामि गुण्डयिष्यावः गुण्डयिष्यामः। आत्मनेपदपक्षे गुण्डयिष्यते गुण्डयिष्येते गुण्डयिष्यन्ते गुण्डयिष्यसे गुण्डयिष्येथे गुण्डयिष्यध्वे गुण्डयिष्ये गुण्डयिष्यावहे गुण्डयिष्यामहे। लोटि परस्मैपदपक्षे गुण्डयतु गुण्डयतात् गुण्डयतां गुण्डयन्तु गुण्डय गुण्डयतात् गुण्डयतं गुण्डयत गुण्डयानि गुण्डयाव गुण्डयाम। आत्मनेपदपक्षे गुण्डयतां गुण्डयेतां गुण्डयन्तां गुण्डयस्व गुण्डयेथां गुण्डयध्वं गुण्डयै गुण्डयावहै गुण्डयामहै। ततः लङि परस्मैपदपक्षे अगुण्डयत् अगुण्डयताम् अगुण्डयन् अगुण्डयः अगुण्डयतम् अगुण्डयत अगुण्डयम् अगुण्डयाव अगुण्डयाम। आत्मनेपदपक्षे अगुण्डयत अगुण्डयेताम् अगुण्डयन् अगुण्डयथः अगुण्डयेथाम् अगुण्डयध्वम् अगुण्डये अगुण्डयावहि अगुण्डयामहि। विधिलिङि परस्मैपदपक्षे गुण्डयेत् गुण्डयेतां गुण्डयेयुः गुण्डयेः गुण्डयेतं गुण्डयेत गुण्डयेयं गुण्डयेव गुण्डयेम। आत्मनेपदपक्षे गुण्डयेत गुण्डयेयातां गुण्डयेरन् गुण्डयेथाः गुण्डयेयाथां गुण्डयेध्वं गुण्डयेय गुण्डयेवहि गुण्डयेमहि। ततः आशीर्लिङि परस्मैपदपक्षे गुण्डयात् गुण्डयास्थां गुण्डयासुः गुण्डयाः गुण्डयास्तं गुण्डयास्त गुण्डयासं गुण्डयास्व गुण्डयास्म। आत्मनेपदपक्षे गुण्डयीषीष्ठ गुण्डयीषीयास्तां गुण्डयीषीरन् गुण्डयीषीष्ठाः गुण्डयीषीयास्थां गुण्डयीषीरन् गुण्डयीषीढ्वं गुण्डयीषीय गुण्डयीषीवहि गुण्डयीषीमहि। लुङि परस्मैपदपक्षे अजुगुण्डत् अजुगुण्डताम् अजुगुण्डन् अजुगुण्डः अजुगुण्डतम् अजुगुण्डत अजुगुण्डम् अजुगुण्डाव अजुगुण्डाम। आत्मनेपदपक्षे अजुगुण्डत अजुगुण्डेताम् अजुगुण्डन्त अजुगुण्डथाः अजुगुण्डेथाम् अजुगुण्डत अजुगुण्डत अजुगुण्डध्वम् अजुगुण्डे अजुगुण्डावहि अजुगुण्डामहि। लृटि परस्मैपदपक्षे अगुण्डयिष्यत् क्षन्तव्यः। लुङि रूपाणि उक्तानि खलु अजुगुण्डत अजुगुण्डेताम् अजुगुण्डन्त इत्यादीनि। अस्तु इदानीं लृङ् लकारः परस्मैपदपक्षे अगुण्डयिष्यत् अगुण्डयिष्यताम् अगुण्डयिष्यन् अगुण्डयिष्यः अगुण्डयिष्यतम् अगुण्डयिष्यत अगुण्डयिष्यम् अगुण्डयिष्याव अगुण्डयिष्याम। आत्मनेपदपक्षे अगुण्डयिष्यत अगुण्डयिष्येताम् अगुण्डयिष्यन्त अगुण्डयिष्यथाः अगुण्डयिष्येथाम् अगुण्डयिष्यध्वम् अगुण्डयिष्ये अगुण्डयिष्यावहि अगुण्डयिष्यामहि। निजभावपक्षे लटि गुण्डति गुण्डतः गुण्डन्ति गुण्डसि गुण्डथः गुण्डथः गुण्डामि गुण्डावः गुण्डामः। आत्मनेपदपक्षे जुगुण्ड जुगुण्डतुः जुगुण्डुः क्षन्तव्यः। लिटि लिटि परस्मैपदपक्षे एव रूपाणि भवन्ति परन्तु लिटि निजभावे जुगुण्ड जुगुण्डतुः जुगुण्डुः जुगुण्डिथ जुगुण्डथुः जुगुण्ड जुगुण्ड जुगुण्डिव जुगुण्डिम। लुटि गुण्डिता गुण्डितारो गुण्डितारः गुण्डितासि गुण्डितास्थः गुण्डितास्थ गुण्डितास्मि गुण्डितास्वः गुण्डितास्मः। लृटि गुण्डिष्यति गुण्डिष्यतः गुण्डिष्यन्ति गुण्डिष्यसि गुण्डिष्यथः गुण्डिष्यथ गुण्डिष्यामि गुण्डिष्यावः गुण्डिष्यामः। लोटि
गुण्डतु गुण्डतातु गुण्डतां गुण्डन्तु गुण्डगुण्डतातु गुण्डतं गुण्डत गुण्डानि गुण्डाव गुण्डाम लङि अगुण्डत् अगुण्डताम् अगुण्डन् अगुण्डः अगुण्डतम् अगुण्डत अगुण्डम् अगुण्डाव अगुण्डाम विधिलिङि गुण्डेत गुण्डेतां गुण्डेयुः गुण्डेः गुण्डेतं गुण्डेत गुण्डेयं गुण्डेव गुण्डेम आशीलिङि गुण्ड्यात् गुण्ड्यास्तां गुण्ड्यासुः गुण्ड्याः गुण्ड्यास्तं गुण्ड्यास्त गुण्ड्यासं गुण्ड्यास्व गुण्ड्यास्म लुङि अगुण्लीत् अगुण्लिष्टाम् अगुण्लिषुः अगुण्डीः अगुण्डिष्टम् अगुण्डिष्ट अगुण्डिषम् अगुण्डिष्व अगुण्डिष्म लृङि अगुण्डिष्यत् अगुण्डिष्यताम् अगुण्डिष्यन् अगुण्डिष्यः अगुण्डिष्यतम् अगुण्डिष्यत अगुण्डिष्यम् अगुण्डिष्याव अगुण्डिष्याम एवं खलु। अग्रे गच्छति कुठि इत्यन्ये नाम अत्र कुठि इत्येवं रीत्यापि केचन पठन्ति। तस्य रूपद्वयं कथयति अवकुण्ठयति अवकुण्ठति नाम अवोपसर्गपूर्वकतया पठन्नस्ति। तथा चेत् कथं रूपाणि कुण्ठयति कुण्ठयतः कुण्ठयन्ति कुण्ठयसि कुण्ठयथः कुण्ठयथ कुण्ठयामि कुण्ठयावः कुण्ठयामः अवकुण्ठ इति शब्दः भवति खलु तद् एतं धातुं पुरस्कृत्य एव सिद्ध्यति। आत्मनेपदपक्षे कुण्ठयते कुण्ठयेते कुण्ठयन्ते कुण्ठयसे कुण्ठयेथे कुण्ठयद्वे कुण्ठये कुण्ठयावहे कुण्ठयामहे लिटि कुण्ठयाञ्चकार कुण्ठयाञ्चकृतुः कुण्ठयाञ्चक्रुः कुण्ठयाञ्चकर्थ कुण्ठयाञ्चकृतुः कुण्ठयाञ्चक्र कुण्ठयाञ्चकार कुण्ठयाञ्चकर कुण्ठयाञ्चकृव कुण्ठयाञ्चकृम भुवः अनुप्रयोगे कुण्ठयां बभूव कुण्ठयां बभूवतुः कुण्ठयां बभूवुः कुण्ठयां बभूविथ कुण्ठयां बभूवथुः कुण्ठयां बभूव कुण्ठयां बभूव कुण्ठयां बभूविव कुण्ठयां बभूविम असः अनुप्रयोगे कुण्ठयामास कुण्ठयामासतुः कुण्ठयामासुः कुण्ठयामासिथ कुण्ठयामासथुः कुण्ठयामास कुण्ठयामास कुण्ठयामासिव कुण्ठयामासिमः आत्मनेपदपक्षे कुण्ठयाञ्चक्रे कुण्ठयाञ्चक्राते कुण्ठयाञ्चक्रिरे कुण्ठयाञ्चकृषे कुण्ठयाञ्चक्राते कुण्ठयाञ्चकृध्वे कुण्ठयाञ्चक्रे कुण्ठयाञ्चकृवहे कुण्ठयाञ्चकृमहे इति इमानि रूपाणि भवन्ति। ततः लोटि परस्मैपदपक्षे कुण्ठयिता कुण्ठयितारौ कुण्ठयितारः कुण्ठयितासि कुण्ठयितास्थः कुण्ठयितास्थः कुण्ठयितास्मि कुण्ठयितास्वः कुण्ठयितास्मः आत्मनेपदपक्षे कुण्ठयिता कुण्ठयितारौ कुण्ठयितारः कुण्ठयितासे कुण्ठयितासाथे कुण्ठयिताध्वे कुण्ठयिताहे कुण्ठयितास्वहे कुण्ठयितास्महे ततः लृटि परस्मैपदपक्षे कुण्ठयिष्यति कुण्ठयिष्यतः कुण्ठयिष्यन्ति कुण्ठयिष्यसि कुण्ठयिष्यथः कुण्ठयिष्यथ कुण्ठयिष्यामि कुण्ठयिष्यावः कुण्ठयिष्यामः आत्मनेपदपक्षे कुण्ठयिष्यते कुण्ठयिष्येते कुण्ठयिष्यन्ते कुण्ठयिष्यसे कुण्ठयिष्येथे कुण्ठयिष्यध्वे कुण्ठयिष्ये कुण्ठयिष्यावहे कुण्ठयिष्यामहे लोटि परस्मैपदपक्षे कुण्ठयतु कुण्ठयतात् कुण्ठयतां कुण्ठयन्तु कुण्ठय कुण्ठयतात् कुण्ठयतं कुण्ठयत कुण्ठयानि कुण्ठयाव कुण्ठयाम आत्मनेपदपक्षे कुण्ठयतां कुण्ठयेतां कुण्ठयन्तां कुण्ठयस्व कुण्ठयेथां कुण्ठयध्वं कुण्ठयै कुण्ठयावहै कुण्ठयामहै लङि परस्मैपदपक्षे अकुण्ठयत् अकुण्ठयताम् अकुण्ठयन् अकुण्ठयः अकुण्ठयतम् अकुण्ठयत अकुण्ठयन् अकुण्ठयाव अकुण्ठयाम आत्मनेपदपक्षे अकुण्ठयत अकुण्ठयेताम् अकुण्ठयन्त अकुण्ठयथाः अकुण्ठयेथाम् अकुण्ठयध्वम् अकुण्ठये अकुण्ठयावहि अकुण्ठयामहि विधिलिङि परस्मैपदपक्षे कुण्ठयेत् कुण्ठयेतां कुण्ठयेयुः कुण्ठयेः कुण्ठयेतं कुण्ठयेत कुण्ठयेयं कुण्ठयेव कुण्ठयेम आत्मनेपदपक्षे कुण्ठयेत कुण्ठयेयातां कुण्ठयेरन् कुण्ठयेथाः कुण्ठयेयाथां कुण्ठयेध्वं कुण्ठयेय कुण्ठयेवहि कुण्ठयेमहि आशीलिङि परस्मैपदपक्षे कुण्ठ्यात् कुण्ठ्यास्तां कुण्ठ्यासुः कुण्ठ्याः कुण्ठ्यास्तं कुण्ठ्यास्ता कुण्ठ्यासं कुण्ठ्यास्व कुण्ठ्यास्म आत्मनेपदपक्षे कुण्ठयिषीष्ठ कुण्ठयिषीयास्तां कुण्ठयिषीरन् कुण्ठयिषीष्ठाः कुण्ठयिषीयास्थां कुण्ठयिषीध्वं कुण्ठयिषीय कुण्ठयिषीवहि कुण्ठयिषीमहि ततः लुङ्लकारे परस्मैपदपक्षे अचुकुण्ठत् अचुकुण्ठताम् अचुकुण्ठन् अचुकुण्ठः अचुकुण्ठतम् अचुकुण्ठत अचुकुण्ठम् अचुकुण्ठाव अचुकुण्ठाम आत्मनेपदपक्षे अचुकुण्ठत अचुकुण्ठेताम् अचुकुण्ठन्त अचुकुण्ठताः अचुकुण्ठेत्थाम्
अचुकुण्ठध्वम् अचुकुण्ठे अचुकुण्ठावहि अचुकुण्ठामहि। लृङि परस्मैपदपक्षे अकुण्ठयिष्यत् अकुण्ठयिष्यताम् अकुण्ठयिष्यन् अकुण्ठयिष्यः अकुण्ठयिष्यतम् अकुण्ठयिष्यत अकुण्ठयिष्यम् अकुण्ठयिष्याव अकुण्ठयिष्याम। आत्मनेपदपक्षे अकुण्ठयिष्यत अकुण्ठयिष्येताम् अकुण्ठयिष्यन्त अकुण्ठयिष्यथाः अकुण्ठयिष्येथाम् अकुण्ठयिष्यध्वम् अकुण्ठयिष्ये अकुण्ठयिष्यावहि अकुण्ठयिष्यामहि। पक्षे नाम अणिजभावपक्षे कुण्ठति कुण्ठत्ताः कुण्ठन्ति कुण्ठसि कुण्ठत्थः कुण्ठतः कुण्ठामि कुण्ठावः कुण्ठामः। ततः लिटि चुकुण्ठ चुकुण्ठत्ता चुकुण्ठ चुकुण्ठतुः चुकुण्ठुः चुकुण्ठ चुकुण्ठितः चुकुण्ठत्थुः चुकुण्ठ चुकुण्ठ चुकुण्ठिव चुकुण्ठिम। लुटि कुण्ठिता कुण्ठितारो कुण्ठितारः कुण्ठितासि कुण्ठितास्थः कुण्ठितास्थः कुण्ठितास्मि कुण्ठितास्वः कुण्ठितास्मः। लृटि कुण्ठिष्यति कुण्ठिष्यतः कुण्ठिष्यन्ति कुण्ठिष्यसि कुण्ठिष्यथः कुण्ठिष्यथः कुण्ठिष्यामि कुण्ठिष्यावः कुण्ठिष्यामः। लोटि कुण्ठतु कुण्ठतात् कुण्ठतां कुण्ठन्तु कुण्ठकुण्ठतात् कुण्ठतं कुण्ठत कुण्ठानि कुण्ठावः कुण्ठामः। लङि अकुण्ठत् अकुण्ठताम् अकुण्ठन् अकुण्ठः अकुण्ठतम् अकुण्ठत अकुण्ठम् अकुण्ठाव अकुण्ठाम। विधिलिङि कुण्ठेत् कुण्ठेतां कुण्ठेयुः कुण्ठेः कुण्ठेतं कुण्ठेत कुण्ठेयं कुण्ठेव कुण्ठेम। आशीलिङि कुण्ठ्यात् कुण्ठ्यास्तां कुण्ठ्यासुः कुण्ठ्याः कुण्ठ्यास्तं कुण्ठ्यास्त कुण्ठ्यासं कुण्ठ्यास्व कुण्ठ्यास्म। लुङि अकुण्ठीत् अकुण्ठिष्टाम् अकुण्ठिषुः अकुण्ठीः अकुण्ठिष्टम् अकुण्ठिष्ट अकुण्ठिषम् अकुण्ठिष्व अकुण्ठिष्म। लृङि अकुण्ठिष्यत् अकुण्ठिष्यताम् अकुण्ठिष्यन् अकुण्ठिष्यः अकुण्ठिष्यतम् अकुण्ठिष्यत अकुण्ठिष्यम् अकुण्ठिष्याव अकुण्ठिष्याम। अग्रे कथयति गुडि इत्यपरे केचन जनाः अत्र गुडि इत्येवं रीत्यापि एतं धातुं पठन्ति। तथा चेत् तदा गुडि इति न गुठि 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 इत्यपरे। तथा चेत् लटि परस्मैपदपक्षे गुण्ठयति गुण्ठयतः गुण्ठयन्ति गुण्ठयसि गुण्ठयथः गुण्ठयथ गुण्ठयामि गुण्ठयावः गुण्ठयामः। अवगुण्ठनम् इत्यादयः प्रयोगः साधयितुं शक्यन्ते। आत्मनेपदपक्षे गुण्ठयते गुण्ठयेते गुण्ठयन्ते गुण्ठयसे गुण्ठयेथे गुण्ठयद्भ्ये गुण्ठये गुण्ठयावहे गुण्ठयामहे। लिटि परस्मैपदपक्षे गुण्ठयाञ्चकार गुण्ठयाञ्चक्रतुः गुण्ठयाञ्चक्रुः गुण्ठयाञ्चकर्थ गुण्ठयाञ्चक्रतुः गुण्ठयाञ्चक्र गुण्ठयाञ्चकार गुण्ठयाञ्चकर गुण्ठयाञ्चकृप गुण्ठयाञ्चकृम। भुवः अनुप्रयोगे गुण्ठयां बभूव गुण्ठयां बभूवतुः गुण्ठयां बभूवुः गुण्ठयां बभूविथ गुण्ठयां बभूवथुः गुण्ठयां बभूव गुण्ठयां बभूव गुण्ठयां बभूविव गुण्ठयां बभूविम। असः अनुप्रयोगे गुण्ठयामास गुण्ठयामासतुः गुण्ठयामासुः गुण्ठयामासिथ गुण्ठयामासथुः गुण्ठयामास गुण्ठयामास गुण्ठयामासिव गुण्ठयामासिम। आत्मनेपदपक्षे गुण्ठयाञ्चक्रे गुण्ठयाञ्चक्राते गुण्ठयाञ्चक्रिरे गुण्ठयाञ्चकृषे गुण्ठयाञ्चक्राथे गुण्ठयाञ्चकृड्वे गुण्ठयाञ्चक्रे गुण्ठयाञ्चकृवहे गुण्ठयाञ्चकृमहे। लुटि गुण्ठयिता गुण्ठयितारौ गुण्ठयितारः गुण्ठयितासि गुण्ठयितास्थः गुण्ठयितास्थ गुण्ठयितास्मि गुण्ठयितास्वः गुण्ठयितास्मः। आत्मनेपदपक्षे गुण्ठयिता गुण्ठयितारौ गुण्ठयितारः गुण्ठयितासे गुण्ठयितासाथे गुण्ठयिताद्वे गुण्ठयिताहे गुण्ठयितास्वहे गुण्ठयितास्महे। लृटि परस्मैपदपक्षे गुण्ठयिष्यति गुण्ठयिष्यतः गुण्ठयिष्यन्ति गुण्ठयिष्यसि गुण्ठयिष्यत्थः गुण्ठयिष्यथ गुण्ठयिष्यामि गुण्ठयिष्यावः गुण्ठयिष्यामः। आत्मनेपदपक्षे गुण्ठयिष्यते गुण्ठयिष्येते गुण्ठयिष्यन्ते गुण्ठयिष्यसे गुण्ठयिष्येथे गुण्ठयिष्यद्वे गुण्ठयिष्ये गुण्ठयिष्यावहे गुण्ठयिष्यामहे। लोटि परस्मैपदपक्षे गुण्ठयतु गुण्ठयतात् गुण्ठयतां गुण्ठयन्तु गुण्ठय गुण्ठयतात् गुण्ठयतं गुण्ठयत गुण्ठयानि गुण्ठयाव गुण्ठयाम। आत्मनेपदपक्षे गुण्ठयतां गुण्ठयेतां गुण्ठयन्तां गुण्ठयस्व गुण्ठयेथां गुण्ठयध्वं गुण्ठयै गुण्ठयावहै गुण्ठयामहै। ततः लङि परस्मैपदपक्षे अगुण्ठयत् अगुण्ठयताम् अगुण्ठयन् अगुण्ठयः अगुण्ठयतम् अगुण्ठयत अगुण्ठयम् अगुण्ठयाव अगुण्ठयाम। आत्मनेपदपक्षे अगुण्ठयत अगुण्ठयेताम् अगुण्ठयन्त
अगुण्ठयत्थाः अगुण्ठयेथाम् अगुण्ठयध्वम् अगुण्ठये अगुण्ठयावहि अगुण्ठयामहि। विधिलिङ्गि परस्मैपदपक्षे गुण्ठयेत गुण्ठयेतां गुण्ठयेयुः गुण्ठयेः गुण्ठयेतं गुण्ठयेत गुण्ठयेयं गुण्ठयेव गुण्ठयेम। आत्मनेपदपक्षे गुण्ठयेत गुण्ठयेयातां गुण्ठयेरन् गुण्ठयेथाः गुण्ठयेयाथां गुण्ठयेध्वं गुण्ठयेय गुण्ठयेवहि गुण्ठयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे गुण्ठ्यात् गुण्ठ्यास्तां गुण्ठ्यासुः गुण्ठ्याः गुण्ठ्यास्तं गुण्ठ्यास्त गुण्ठ्यासं गुण्ठ्यास्व गुण्ठ्यास्म। आत्मनेपदपक्षे गुण्ठयिषीष्ट गुण्ठयिषीयास्तां गुण्ठयिषीरन् गुण्ठयिषीष्ठाः गुण्ठयिषीयास्थां गुण्ठयिषीढ्वं गुण्ठयिषीय गुण्ठयिषीवहि गुण्ठयिषीमहि। ततः लुङि परस्मैपदपक्षे अजुगुण्ठत् अजुगुण्ठताम् अजुगुण्ठन् अजुगुण्ठः अजुगुण्ठतम् अजुगुण्ठत अजुगुण्ठम् अजुगुण्ठाव अजुगुण्ठाम। आत्मनेपदपक्षे अजुगुण्ठत अजुगुण्ठेताम् अजुगुण्ठन्त अजुगुण्ठताः अजुगुण्ठेथाम् अजुगुण्ठध्वम् अजुगुण्ठे अजुगुण्ठावहि अजुगुण्ठामहि। ततः लृङ्लकारे परस्मैपदपक्षे अगुण्ठयिष्यत् अगुण्ठयिष्यताम् अगुण्ठयिष्यन् अगुण्ठयिष्यः अगुण्ठयिष्यतम् अगुण्ठयिष्यत अगुण्ठयिष्यम् अगुण्ठयिष्याव अगुण्ठयिष्याम। आत्मनेपदपक्षे अगुण्ठयिष्यत अगुण्ठयिष्येताम् अगुण्ठयिष्येताम् अगुण्ठयिष्यन्त अगुण्ठयिष्यथाः अगुण्ठयिष्येथाम् अगुण्ठयिष्यध्वम् अगुण्ठयिष्ये अगुण्ठयिष्यावहि अगुण्ठयिष्यामहि। णिजभावपक्षे गुण्ठति गुण्ठतः गुण्ठन्ति गुण्ठसि गुण्ठथः गुण्ठतः गुण्ठामि गुण्ठावः गुण्ठामः। लिटि जुगुण्ठ जुगुण्ठतुः जुगुण्ठुः जुगुण्ठिथ जुगुण्ठथुः जुगुण्ठ जुगुण्ठ जुगुण्ठिव जुगुण्ठिम। लुटि गुण्ठिता गुण्ठितारो गुण्ठितारः गुण्ठितासि गुण्ठितास्थः गुण्ठितास्थ गुण्ठितास्मि गुण्ठितास्वः गुण्ठितास्मः। लृटि गुण्ठिष्यति गुण्ठिष्यतः गुण्ठिष्यन्ति गुण्ठिष्यसि गुण्ठिष्यथः गुण्ठिष्यथ गुण्ठिष्यामि गुण्ठिष्यावः गुण्ठिष्यामः। लोटि गुण्ठतु गुण्ठतात् गुण्ठतां गुण्ठन्तु गुण्ठगुण्ठतात् गुण्ठतं गुण्ठत गुण्ठानि गुण्ठाव गुण्ठाम। लङि अगुण्ठत् अगुण्ठताम् अगुण्ठन् अगुण्ठः अगुण्ठतम् अगुण्ठत अगुण्ठम् अगुण्ठाव अगुण्ठाम। विधिलिङ्गि गुण्ठेत गुण्ठेतां गुण्ठेयुः गुण्ठेः गुण्ठेतं गुण्ठेत गुण्ठेयं गुण्ठेव गुण्ठेम। आशीर्लिङ्गि गुण्ठ्यात् गुण्ठ्यास्तां गुण्ठ्यासुः गुण्ठ्याः गुण्ठ्यास्तं गुण्ठ्यास्त गुण्ठ्यासं गुण्ठ्यास्व गुण्ठ्यास्म। लुङि अगुण्ठीत् अगुण्ठिष्टाम् अगुण्ठिषुः अगुण्ठीः अगुण्ठिष्टम् अगुण्ठिष्ट अगुण्ठिषम् अगुण्ठिष्व अगुण्ठिष्म। लृङि अगुण्ठिष्यत् अगुण्ठिष्यताम् अगुण्ठिष्यन् अगुण्ठिष्यः अगुण्ठिष्यतम् अगुण्ठिष्यत अगुण्ठिष्यम् अगुण्ठिष्याव अगुण्ठिष्याम इति इमानि रूपाणि अत्र भवन्ति। अग्रिमः धातुः द्रष्टव्यः। अग्रे अस्ति धातुः खुडि इति खुडिखण्डने। तस्य परस्मैपदपक्षे लिटि लटि खुण्डयति खुण्डयतः खुण्डयन्ति खुण्डयसि खुण्डयथः खुण्डयथ खुण्डयामि खुण्डयावः खुण्डयामः। आत्मनेपदपक्षे खुण्डयते खुण्डयेते खुण्डयन्ते खुण्डयसे खुण्डयेथे खुण्डयध्वे खुण्डये खुण्डयावहे खुण्डयामहे। लिटि परस्मैपदपक्षे खुण्डयाञ्चकार खुण्डयाञ्चक्रतुः खुण्डयाञ्चक्रुः खुण्डयाञ्चकर्थ खुण्डयाञ्चक्रतुः खुण्डयाञ्चक्र खुण्डयाञ्चकार खुण्डयाञ्चकर खुण्डयाञ्चकृप खुण्डयाञ्चकृम। भुवः अनुप्रयोगे खुण्डयां बभूव खुण्डयां बभूवतुः खुण्डयां बभूवुः खुण्डयां बभूविथ खुण्डयां बभूवथुः खुण्डयां बभूव खुण्डयां बभूव खुण्डयां बभूविव खुण्डयां बभूविम। असः अनुप्रयोगे खुण्डयामास खुण्डयामासतुः खुण्डयामासुः खुण्डयामासिथ खुण्डयामासथुः खुण्डयामास खुण्डयामास खुण्डयामासिव खुण्डयामासिम खुण्डयामासिव खुण्डयामासिम। ततः आत्मनेपदपक्षे खुण्डयाञ्चक्रे खुण्डयाञ्चक्राते खुण्डयाञ्चक्रिरे खुण्डयाञ्चक्रुषे खुण्डयाञ्चक्राथे खुण्डयाञ्चक्रुढ्वे खुण्डयाञ्चक्रे खुण्डयाञ्चकृवहे खुण्डयाञ्चकृमहे। लुटः आरभ्यरूपाणि अस्य धातोः अग्रिमे
पाठे वयं वदिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्य चुरादिप्रकरणस्य अस्माकं क्रमे एषः नवमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।